ॐ यं ब्रह्म वेदान्तविदो वदन्ति परं प्रधानं पुरुषस्तथानि विश्वोद्गते कारणमीश्वरं वा तस्मै नमो विघ्नविनाशनाय। ॐ यं ब्रह्मा वरुणेन्द्र रुद्र मरुत शृण्वन्ति दिव्ये सवे वेदे विसाङ्गपदक्रमोपनिषदे गायन्ति यं सामुगा ध्यानावस्थि तद्गतेन मनसा पश्यन्ति यं योगिनो यशान्तन्न विदो सुरासुरगणा देवाय तस्मै नमः देवाय तस्मै नमः। ओम यानि कानि च पापानि ज्ञातकृतानि च तानि सर्वाणि नश्यन्तु प्रदक्षिणां पदे पदे। ओम देवाभिवन्दितम् ओम आत्माभिवन्दितम् ओम सुता मया वरदा वेदमाता प्रचोदयन्तं पावमानि द्विजानम् आयु प्राणं प्रजां पशुं कीर्तिं द्रविणं ब्रह्मवचसं मह्यं दत्त्वा व्रजत ब्रह्मलोकम्। बोले गायत्री माता की जय।